संस्कृत EPG पाठशालायां भवतां सर्वेषां स्वागतं व्याहरामि। अहमस्मि डाक्टर् नारायणः, तिरुपतिस्थ राष्ट्रीयसंस्कृतविद्यापीठे द्वैतवेदान्तविभागे सहायकप्राध्यापकः अस्मि। इदानीं भारतीयदार्शनिकसम्प्रदायः विषयवस्तु इति प्रधानशीर्षिकाम् आलम्ब्य तत्र बौद्धदर्शनस्य परिचयः तथा बौद्धदर्शने विद्यमानानां विभागानां च निरूपणं किञ्चित् मया क्रियते। बुद्धः एव बौद्धदर्शनस्य प्रवर्तकः इति ज्ञायते एव भवद्भिः सर्वैरपि। बुद्धजननात् पूर्वम् अस्मिन् आर्यावर्ते बहवः वादाः प्रवृत्ताः आसन्। तेषु वादेषु ब्राह्मणवादः, श्रमणवादः इति वादद्वयं प्रसिद्धतया श्रूयते। तत्र ब्राह्मणानाम् अयं वादः आसीत्, अस्ति परोलोकः, अस्ति पापं पुण्यम्, अस्ति च कर्म, अस्ति च कर्मफलम्, अस्ति च कर्मफलविपाकः। एवं प्रेत्यभावानन्तरं जीवः अस्ति इत्यादि वादाः ब्राह्मणानाम् आसन्। तत्र विशेषतः ब्राह्मणाः वेदान् आश्रित्य यज्ञयागादिकं कुर्वन्तः आसन्, परन्तु श्रमणाः एतद्विरुद्धाः आसन्। ते वदन्ति स्म प्रेत्यभावानन्तरम् आत्मनः अस्तित्वं नास्ति, परलोकः नास्ति, धर्मः नास्ति इत्यादि रीत्या ते नास्ति कर्म, नास्ति कर्मफलं, नास्ति कर्मफलविपाकः इति ते वदन्ति स्म। एवं तत्र तत्र गोष्ठीषु ब्राह्मणानां श्रमणानां च विवादः प्रावर्तत। एतादृश सन्दर्भे ब्राह्मणानां श्रमणानां च परिस्थितिः एवमासीत् काक उलूकवत्। अतः यत्र ब्राह्मणाः भवन्ति स्म तत्र श्रमणाः नागच्छन्ति स्म, यत्र श्रमणाः भवन्ति स्म तत्र ब्राह्मणाः न भवन्ति स्म। एवं एतेषां मध्ये परस्परं कलहः महान् आसीत्। एतादृशसन्दर्भे एव बुद्धस्य जननं समभवत्। अयं बुद्धः उभयोरपि मार्गं परित्यज्य मध्यममार्गं स्वीकृतवान् इति इतिहासज्ञानेन अवश्यं निश्चेतुं शक्यते। एवमेव तदानीन्तनकाले बुद्धः किं कृतवान् इत्युक्ते तत्र श्रमणाः यद्यपि द्विविधाः आसन्, आस्तिकाः नास्तिकाः इति, परन्तु त्रिपिटके तावत् नास्तिकानामेव श्रमणानाम् उद्धारः क्रियते, न आस्तिकानां। ये आस्तिकाः आसन् तेपि केचन ब्राह्मण विरोधम् अत्यन्तं न कुर्वन्तः, तेपि ब्राह्मणैः सह मिलित्वा किञ्चित् साधनं विचारादिकं प्रवर्तयन्ति स्म। परन्तु ये तु अत्यन्तं नास्तिकाः आसन् ते एव ब्राह्मणविरोधिनः आसन्। ब्राह्मणास्तु गृहस्थाः आसन्। ते गृहस्थजीविनः सन्तः तत्र तत्र यज्ञयागादिकं कृत्वा अत्यन्तं प्रतिष्ठां ते प्राप्तवन्तः आसन्। तेषाम् अयम् अभिप्रायः भवति, ते कर्मकाण्डप्रधानाः आस्तिकाः, सुकृतदुष्कृतकर्मणां फलं फलविपाकश्च अस्ति इति मन्वानः, तथा अत्यन्तं सरलाः निस्पृहाः विद्याव्यसनिनश्च ते ब्राह्मणाः आसन्। अतः ते लोके अत्यन्तं प्रसिद्ध यशस्काः ते अभूवन्। परन्तु शनैः शनैः किं जातं लोके इत्युक्ते यज्ञयागादिषु पशुहिंसा तावत् विहिता आसीत्, परन्तु
एते श्रमणाः एवं प्रचारम् अकुर्वन् भोः पश्यन्तु प्राणिहिंसा न कर्तव्या पशुहिंसा न कर्तव्या इति स्वकीयं वादं ते उपस्थापितवन्तः। श्रमण उपदेशेन प्रबोधिताः जनाः कर्मकाण्डविरोधिनः सञ्जाताः। पशुवधेन ते उद्विग्नाः समभवन्। प्रायः तदा यज्ञयागादिक्रियाकलापः हीनतां प्राप्तः। गृहे गृहे तत्त्वविद्याचर्चा तदारभ्य प्रावर्तत। तत्त्वज्ञानं सर्वातिशायि इति तात्कालिकं लोकहृदयं समभूत्। एतत्कालिकाः स्वात्मारामाः मुनयः अरण्ये आश्रमेषु तत्त्वचिन्तनारताः न्यवसन्। गृहस्थाः जिज्ञासवोऽपि तत्रैव अरण्ये तेषां सकाशात् तत्त्वविद्याधिगमाय गच्छन्ति स्म। येषु श्रमणेषु ब्राह्मणेषु तापसवृत्तयः अपि तत्त्वचिन्तकाः अभूवन्। ये शरीरक्लेशमपि तत्त्वाधिगम उपायं मन्यन्ते स्म तादृशाः ते सर्वेपि मिलित्वा तत्त्वचिन्तने रताः आसन्। इमे तावत् वृक्षमूलनिकेतनाः अरण्यवासाः श्मशानवासाः वा भूत्वा स्वस्वमार्गे अभिरताः आसन्। अस्मिन्नेव काले यदा हि इयं दार्शनिकी चिन्ता आर्यावर्तस्य गृहे गृहे प्राचुर्येण प्रावर्तत, यद्गृहस्थाः अपि स्वकीयं गृहं त्यक्त्वा अनिकेतनाः भूत्वा भिक्षावृत्तिं स्वीकृत्य समुत्सुकाः तत्त्वज्ञानाय प्रयतन्ते स्म, तदा भगवान् बुद्धः शाक्यवंशे क्षत्रियकुले गौतमगोत्रे नाम्ना सिद्धार्थः कपिलवस्तुनगरे महाराजशुद्धोदनस्य गृहे अवातरत्। अयं मध्यमे वयसि एव श्रद्धया वीर्येण स्मृत्या समाधिना प्रज्ञोद्रेकेण च सम्यक् सम्बोधम् अवाप। चित्तनिर्वाणम् अध्यगमत्, तृष्णाक्षयं च अकार्षीत्। सम्यक् सम्बुद्धेन च तेन बहुजनहिताय बहुजनसुखाय मध्यममार्गावलम्बिनी दुःखं दुःखसमुदयः दुःखनिरोधः दुःखनिरोधगामिनी च प्रतिपदा इत्येवं रूपाणि चत्वारि आर्यसत्यानि तेन आविष्कृतानि। तल्लब्धये च आर्य अष्टाङ्गिको मार्गः तेन उपदिष्टः आसीत्। इत्येवं भगवान् बुद्धस्य अवतारप्रसङ्गः अस्माभिः इदानीम् अवलोकितः। एतदाधारीकृत्य कथं वा बुद्धोपदेशानां प्रसारः प्रचारः समभवत् इति किञ्चित् वयं चिन्तयामः। भगवन्तो बुद्धाः तदानीन्तनब्राह्मणाः इव ते ईश्वरसत्तां वेदप्रामाण्यं वा ते न स्वीचक्रुः। परन्तु श्रमणा इव अत्यन्तं नास्तिकवादमपि ते न स्वीचक्रुः। अपि तु इमौ उभावपि मार्गौ विहाय मध्यममार्गं ते उपदिदिशुः। ईश्वरसत्ताम् अस्वीकृत्यापि ते पुनर्जन्म परलोकादिविषये प्रतिपन्नाः कर्म कर्मफलसम्बन्धं च ते स्वीचक्रुः। इयमेव बुद्धोपदेशानाम् उपलभा यत्तदानीन्तने आर्यावर्ते नास्तिकवादोऽयम् अस्तमितः। तावत्पर्यन्तम् आसीत् श्रमणानां नास्तिकवादः। नास्ति परोलोकः, नास्ति कर्म, नास्ति कर्मफलसम्बन्धः, नास्ति कर्मफलविपाकः इत्यादि वादः आसीत् श्रमणानां। परन्तु यदा बुद्धोपदेशः सर्वत्र प्रसृतः आसीत् तदा प्रायः नास्तिकवादः अस्तमितः समभवत्। आर्यसंस्काराश्च पुनः प्रतिष्ठाम् आपुः। एवं बौद्धसिद्धान्तानां चतुरस्रगत्या पराक्रमेण ते पूर्वोक्ताः नास्तिकाः तापसाश्च लोके प्रभावहीनाः निश्रीकाश्च समभवन्। बुद्धपथ परिव्राजां भिक्षूणां संघश्च सर्वत्र गृहस्थानां नागरिकाणां राज्ञां सम्राजां च प्रश्रयम् उपलभ्य सर्वतः भावेन
उन्नतिम् अवाप। सम्राजि अशोकेतु महिं शासति सति भिक्षुसङ्गोऽयम् आर्यावर्ते प्रहररविवत् देदीप्यमानः आसीत्। एवं बुद्धस्य प्रभावः अशोकस्य काले कथम् आसीत् इति अस्माभिः अवलोकितं। ततः अनन्तरं किं जातं, बौद्धदर्शनस्य अवस्था कीदृशी आसीत् इति किञ्चित् पश्यामः। सङ्घे अयं भिक्षुसङ्घः इति तत्र प्रसिद्धः आसीत्। ये बुद्धोपदेशं सर्वत्र प्रचारयन्तः आसन्, प्रसारयन्तः आसन्, तेषां सङ्घस्य नाम भवति भिक्षुसङ्घः। तस्य परिस्थितिः अनन्तरकाले कीदृशी आसीत् इति किञ्चित् चिन्तयामः। सङ्घे अनन्तरं नैके विभागाः समभवन्। भगवतो बुद्धस्य महापरिनिर्वाणानन्तरम् अयं भिक्षुसङ्घः गच्छता कालेन महासाङ्घिकनिकायः स्थविरनिकायश्च इति निकायद्वये विभक्तः अभूत्। तत्र स्थविरनिकायः विनयानुरोधी, महासाङ्घिकनिकायस्य उदारचिन्तकस्य प्रतिद्वन्द्वी आसीत्। एवं महासाङ्घिकनिकायः स्थविरनिकायः एतौ द्वावपि पुनः एवं विभक्तौ स्तः। आर्यमहासाङ्घिकनिकायः, आर्यस्थविरनिकायः, आर्यमूलसर्वास्तिवादनिकायः, आर्यमहासम्मितिनिकायः इति चतुर्धा तौ द्वावपि पुनः विभक्तौ। एवं गच्छता कालेन पुनः चतुर्णां येषामपि 18 भेदाः सञ्जाताः। तत्र आर्यमहासाङ्घिकनिकायस्य 7 विभागाः, आर्यस्थविरनिकायस्य 3 भागाः तत्र पुनः सञ्जाताः, आर्यमूलसर्वास्तिवादनिकायस्य 4 इति, आर्यमहासम्मितिनिकायस्य च 4। एवं 3, 4, 4, 7 मिलित्वा 18 विभागाः तत्र सञ्जाताः। एवं अयं भिक्षुसङ्घः महापरिनिर्वाणानन्तरं, तत्र महावीरस्य बुद्धस्य परिनिर्वाणानन्तरं 300 वर्षेषु एव विचारभेदेन 18धा विभक्तः अभूत्। तत्र आर्यमूलसर्वास्तिवादस्य अपि इमे 4 भेदाः सञ्जाताः। मूलसर्वास्तिवादनिकायः, धर्मगुप्तनिकायः, महिषासकनिकायः, काश्यपीयनिकायश्च इति एवं निकायभेदाः तत्र दृश्यन्ते। येषु स्थविरनिकायः दक्षिणापथे नाम सिंहलद्वीपादिषु, महासाङ्घिकनिकायो मगधे, दक्षिणापथे तावत् तत्र महास्थविरनिकायः प्रसिद्धः आसीत्, महासाङ्घिकनिकायस्तावत् मगधे प्रसिद्धः आसीत्। एवं तत्र काश्मीरेषु मूलसर्वास्तिवादः प्रसिद्धः आसीत्, महासम्मितिनिकायश्च लाटप्रदेशे सिन्धुप्रदेशे च प्राधान्येन प्रसिद्धिम् अगात्। एवं तत्र तत्र देशेषु राज्ञाम् आश्रयेण ते वादाः प्रसिद्धिं गताः दृश्यन्ते स्म। अत्र विशेषतः बौद्धानां दर्शने कश्चन विभागः विद्यते, सर्वास्तिवादविभागः इति। एतेषाम् अभिप्राये एते प्रायः मूलसर्वास्तिवादः इति अस्य नाम भवति। सर्वतो अधिकतमः प्रचारः प्रभावश्च सर्वास्तिवादस्यैव पूर्वं दृश्यते स्म। सर्वं बाह्यम् आध्यात्मिकं वस्तुजातम् अस्ति इति ते मन्यन्ते स्म। अतः ते सर्वास्तिवादिनः सञ्जाताः। धर्मगुप्तमहीशासक काश्यपीयनिकायाः अपि सामान्येन एतन्निकाय अन्तर्भूताः एव आसन्। न किमपि प्रमुखं वैशिष्ट्यम् अस्ति एषु निकायेषु। गान्धारेषु काश्मीरेषु च अयमेव निकायः वैभाषिकनिकायनाम्ना ख्यातिम् अवाप। विभाषया दिव्यन्ति चरन्ति वा इति वैभाषिकाः इति वैभाषिकशब्दस्य व्युत्पत्तिः भवति। नाम ज्ञानप्रस्थानग्रन्थस्य व्याख्या काचित् आसीत्, तस्याः नाम वर्तते विभाषा इति। तस्याः व्याख्यायाः रचयिता भवति वसुमित्रः इति। ज्ञानप्रस्थानस्य च रचयिता सर्वास्तिवादी
कात्यायनी पुत्रः इति इतिहासज्ञाः वदन्ति। अस्याः विभाषायाः रचनाकालः प्रायः महाराजकनिष्कतः परवर्ती भवति। अस्यां व्याख्यायां सर्वास्तिवादनिकायस्य प्रमुखाणां सर्वेषाम् आचार्याणां मतानि यथायथम् उपनिबद्धानि दृश्यन्ते। महाविभाषाशास्त्रम् इति च अस्य पूर्णं नाम भवति। अस्याश्च अत्यन्त विपुलकायत्वेन जिज्ञासूनां दुरधिगमतया आचार्येण वसुबन्धुना कालान्तरे अभिधर्मकोशनाम्ना अस्यैव ग्रन्थस्य वसुमित्रेण संक्षेपः अकारि। एवं वैभाषिकनयः इति तत्र प्रसिद्धः आसीत्। तत्र वैभाषिकाः वदन्ति यत्किञ्चित् इदं जगति सत् तत्सर्वं वैभाषिकनये विषयभेदेन द्विधा विभक्तुं शक्यते। विषयिगतविभागे तत्र त्रयः भेदाः भवन्ति। पञ्चस्कन्धाः, 12 आयतनानि एवं 18 धातवश्च। विषयगतविभागः अपि द्विविधः भवति, संस्कृत असंस्कृतभेदेन। तत्र संस्कृताः धर्माः भवन्ति कारणजनिताः, अत एव ते अस्थायिनः भवन्ति, अनित्याः भवन्ति, गतिमन्तः सास्रवाश्च। असंस्कृताश्च धर्माः न कारणजनिताः इति ते शाश्वताः भवन्ति, नित्याः भवन्ति, निश्चलाः भवन्ति, अनास्रवाश्च भवन्ति। वैभाषिकानां मते एवं संक्षेपतया वक्तुं शक्यते। सर्वं वस्तु क्षणचतुष्टयमात्र अवस्थायी इति तेषाम् अभिप्रायः। तेषु प्रथमक्षणः भवति उत्पत्तिक्षणः, द्वितीयक्षणः अस्तित्वक्षणः, तृतीयक्षणः विलयनक्षणः, चतुर्थः क्षणः अन्तिमः भवति। चतुर्थः क्षणः अन्तिमश्च विनाशक्षणः इति। अयमेव बौद्धानां क्षणिकवादः इति अत्यन्तं प्रसिद्धः आसीत्। तदनन्तरं सौत्रान्तिकवादः इति कश्चन वादः विद्यते। सूत्रान्तमेव प्रमाणं येषां ते इति सौत्रान्तिकशब्दस्य व्युत्पत्तिः दृश्यते। इमेपि सौत्रान्तिकाः सर्वास्तिवादिनः एव। इमे बाह्यजगतः सत्ताम् अनुमानेन प्रतिष्ठापयन्ति, न तु प्रत्यक्षेण। ते हि मन्यन्ते वैभाषिकाः इव सौत्रान्तिकाः अपि आत्मनः ईश्वरस्य वा सत्तां न स्वीकुर्वन्ति। सृष्टेः अयं क्रमः अनादिः अनन्तश्च, न अस्याः कोऽपि निर्माता विद्यते। सर्वास्तिवादाभिमानिनौ इमौ द्वावपि नयौ स्थविरनिकाय अन्तःपातिनौ एव इति विदुषां सम्मतिः। एवं सौत्रान्तिकवादः दृष्टः। माध्यमिकवादः भवति अनन्तरं। सर्वशून्यवादिनः भवन्ति माध्यमिकाः। ते पुनः एवं मन्यन्ते सर्वं वस्तु स्वगुणसमाहारमात्रम् इति। एवं सति आत्मा स्वगुणात् चैतन्यात् अतिरिक्तं नान्यत् किञ्चित् वस्तु। नाम स्वगुणस्वरूपमेव भवति आत्मा। यद्यात्मा स्वकर्मभिः दर्शनस्पर्शनादिभिः भिन्नः तर्हि इमानि दर्शनस्पर्शनादीन्यपि किम् आत्मना विना न भवितुं शक्नुयुः। अतः येषां मते सर्वम् इदं चराचरं शून्यं, किमिदं शून्यं, शून्यं परमं तत्त्वम् इति ते वदन्ति। तत्र अयम् एकः श्लोकः विद्यते। न सन् नासन् न सदसत् न चापि अनुभयात्मकं चतुष्कोटिविनिर्मुक्तं तत्त्वं माध्यमिका विदुः इति। तदिदं शून्यं सदसद्विशिष्टं किमपि अनिर्वचनीयं वस्तु इति शून्यवादिनः एते माध्यमिकाः वदन्ति। तत्र अनन्तरकालिकः वादः भवति योगाचारवादः इति। ते तु विज्ञानवादिनः भवन्ति। तत्र आचार्य असङ्गः एव अस्य वादस्य प्रवक्ता भवति। आर्यमैत्रेयश्च अस्य प्रतिष्ठापकः भवति। महायानसूत्रालङ्कारम् अनयोः एव रचना भवति। तत्र मूलं मैत्रेयस्य, टीका भवति असङ्गमहाभागस्य। इदम् आचार्य असङ्गस्य दर्शनं समन्वयमूलकम् आसीत्। यतोहि अत्र वैभाषिकाणां पुद्गलनैरात्म्यं विद्यते,
सौत्रान्तिकानां क्षणिकवादः विद्यते, माध्यमिकानां नागार्जुनप्रमुखाणां शून्यवादश्च इति सर्वेपि वादाः अत्र प्रतिपादिताः सन्ति। अत्र विज्ञानमेव सत्वम्, अनन्तरं तदिदं सर्वं दृश्यमानम् अनुभूयमानम् आध्यात्मिकं भौतिकं च जगत् विज्ञानम् अधिष्ठितं विज्ञानमयमेव भवति इति ते वदन्ति। अस्मिन् वादे अष्टौ विज्ञानानि भवन्ति। तानि च यथा चक्षुः, श्रोत्रं, घ्राण, जिह्वा विज्ञानानि चत्वारि। पंचमं भवति कार्यविज्ञानं, षष्ठं भवति मनोविज्ञानं, सप्तमं भवति क्लिष्टमनोविज्ञानम्, अष्टमं भवति आलयविज्ञानम् इति अष्टौ तत्र विज्ञानानि भवन्ति। एवं तत्र योगाचारमतस्य परिचयः अस्माभिः इदानीं कृतः। बौद्धानाम् आहत्य प्रधानानि तत्त्वानि कानि भवन्ति इति किञ्चित् पश्यामः। बौद्धानां सुगतो देवः विश्वं च क्षणभङ्गुरम् आर्यसत्याख्यया तत्त्व चतुष्टयमिदं क्रमात् इति प्रसिद्धः श्लोकः। बौद्धमते भगवान् बुद्धः एव देवता, अयमेव बौद्धमतप्रवर्तकः, समस्तमिदं विश्वं क्षणिकमेव, तेन चत्वारि आर्यसत्यानि उपदिष्टानि। तानि कानि इति चेत् दुःखं, समुदयः, मार्गः, निरोधश्च इति चत्वारि आर्यसत्यानि भवन्ति। तत्र प्रथमम् आर्यसत्यं भवति दुःखं नाम। दुःखं संसारिणस्कन्धाः ते च पञ्चप्रकीर्तिताः विज्ञानं, वेदना, संज्ञा, संस्कारो रूपमेव च इति दुःखविषये कश्चन श्लोकः तैः तत्र ग्रन्थेषु उक्तः। तत्र भवति दुःखं नाम विज्ञानस्कन्धः, रूपस्कन्धः, वेदनास्कन्धः, संज्ञास्कन्धः, संस्कारस्कन्धः इति पञ्चस्कन्धाः एते तत्र दुःखम् इति उच्यन्ते। विज्ञानस्कन्धः नाम विज्ञानं तत्र द्विविधं भवति, आलयविज्ञानं, प्रवृत्तिविज्ञानं च इति। अहमिति अकारम् आलयविज्ञानं, तत्सन्तान एव आत्मा, इदम् आकारं प्रवृत्तिविज्ञानं नाम अहम् इति यज्ञानं भवति तत् आलयविज्ञानम्, इदम् इति यज्ञानं भवति तत् प्रवृत्तिविज्ञानम् इति उच्यते। रूपस्कन्धः अनन्तरं भवति, तच्च प्रवृत्तिविज्ञानं विषयाकारेण परिणतं रूपस्कन्धशब्देन उच्यते। रूप्यत ईदृशम् इति परिच्छिद्यते तद्रूपम् इति व्युत्पत्त्या रूपस्कन्धः नाम बाह्यपदार्थानां ज्ञानम्। इदमिति इदम्, अयं घटः, इदं पुस्तकम् इत्यादि ज्ञानं यद्भवति तत् प्रवृत्तिविज्ञानम् इति उच्यते। रूप्यते अनेन तद्रूपम् इति व्युत्पत्त्या इन्द्रियाण्यपि रूपस्कन्धशब्देन उच्यन्ते। इन्द्रियाणि हि चैत्तान्येव न तु भौतिकानि एतेषां मते। अनन्तरं भवति वेदनास्कन्धः। विज्ञानस्कन्धस्य रूपस्कन्धेन सह सम्बन्धात् जायमाने सुखदुःखे वेदनास्कन्धः इति उच्यते। सुखदुःखे च अभौतिके चित्तपरिणामभूते एव। अनन्तरं भवति संज्ञास्कन्धः। संज्ञा नाम नाम, कस्यचित् वस्तुनः किमपि नाम भवति तदेव संज्ञास्कन्धः इति उच्यते। घटादि नाम संज्ञास्कन्धः। संज्ञा नाम सचेतन अचेतन स्वरूपव्यवहरणं, संज्ञामात्रमेव तत् केवलं नाममात्रमेव। यत् व्यवहारे काचित् कलत्रम् इति व्यवह्रियते, कश्चन भर्ता इति व्यवह्रियते, कश्चन पतिः इति, अपरः कश्चन पुत्रः इति आहूयते, तत्सर्वम् अपारमार्थिकमेव। घटादौ नामरूपात्मकांशद्वयं मध्ये तत्र नामात्मकं रूपात्मकं। घटस्य किञ्चित् रूपं भवति, किमपि किञ्चित् नाम भवति। तर्हि अस्मिन् प्रपञ्चे नामात्मकं रूपात्मकञ्च तत्र वस्तुद्वयं तत्र भवति। अतः नामरूपात्मकयोः मध्ये रूपांशे भौतिकः, नामांशस्तु अभौतिकः इति संज्ञास्कन्धः तैः निरूपितः।
ಸಂಸ್ಕಾರಸ್ಕಂದಃ ಭವತಿ ರಾಗದ್ವೇಷಾದಯಃ ಸಂಸ್ಕಾರಸ್ಕಂದಶಬ್ದೇನ ಉಚ್ಯಂತೆ ತೇಪಿ ಅಭೌತಿಕಾಃ ಚೈತ್ತಾಃ ಏವ ಸ ಏವಾಯಂ ದೇವದತ್ತಃ ಇತ್ಯಾದಿ ಜ್ಞಾನೋತ್ಪತ್ತಿ ಕಾರಣೀಭೂತ ಪೂರ್ವಾನುಭವಜನಿತ ವಾಸನಾ ತನ್ನಿಮಿತ್ತಕ ರಾಗದ್ವೇಷಾದಯಶ್ಚ ಸಂಸ್ಕಾರಸ್ಕಂದಾಃ ಭವಂತಿ. ಇದಂ ಸರ್ವಂ ವಸ್ತುಜಾತಂ ದುಃಖಸಾಧನತ್ವಾತ್ ದುಃಖಾಯತನಂ ಇತಿ ಉಪಚರ್ಯತೆ. ದುಃಖಾಯತನತ್ವಾಚ್ಚ ದುಃಖಂ ಇತ್ಯಪಿ ಉಪಚರ್ಯತೆ. ದ್ವಿತೀಯಂ ಆರ್ಯಸತ್ಯಂ ಭವತಿ ಸಮುದಯಃ ಇತಿ. ಸಮುದಯೋ ನಾಮ ದುಃಖ ಕಾರಣಂ. ಏತಾವತ್ಪರ್ಯಂತಂ ದುಃಖಂ ನಿರೂಪಿತಂ. ದುಃಖಸ್ಯ ಕಾರಣಂ ಕಿಂ ಭವತಿ ಇತಿ ಚೇತ್ ತತ್ರ ಉಚ್ಯತೆ ಸಮುದಯಃ ಇತಿ. ಸಹ ದ್ವಿವಿಧಃ ಭವತಿ ಪ್ರತ್ಯಯೋಪನಿಬಂಧನಃ ಹೇತೂಪನಿಬಂಧನಶ್ಚ ಇತಿ. ಇದಂ ಪ್ರತ್ಯಯಫಲಂ ಇತಿ. ಇದಂ ಕಾರ್ಯಂ ಯೇ ಅನ್ಯೇ ಹೇತವಃ ಪ್ರತ್ಯಯಂತಿ ಗಚ್ಚಂತಿ ತೇಷಾಂ ಅಯಮಾನಾನಾಂ ಹೇತೂನಾಂ ಭಾವಃ ಪ್ರತ್ಯಯತ್ವಂ ಕಾರಣ ಸಮವಾಯಃ ತನ್ಮಾತ್ರಸ್ಯ ಫಲನಂ ಚೇತನಸ್ಯ ಕಸ್ಯಚಿತ್ ಇತಿ ಸೂತ್ರಾರ್ಥಃ ಭವತಿ. ಇದಂ ಪ್ರತ್ಯಯಫಲಂ ಇತಿ ಸೂತ್ರಂ ಭವತಿ ತೇಷಾಂ. ತತ್ರ ದೃಷ್ಟಾಂತಮುಖೇನ ಅಸ್ಯ ಸೂತ್ರಸ್ಯ ಅರ್ಥಂ ಪಶ್ಯಾಮಃ. ತತ್ರ ಪೃಥಿವೀ ಧಾತುಃ ಕಾಯಸ್ಯ ಕಾಠಿಣ್ಯಂ ಸಂಪಾದಯತಿ, ಗಂಧಂಚ ಸಂಪಾದಯತಿ. ಏವಂ ಅಬ್ ಧಾತುಃ ಸ್ನೇಹಂ ರಸಂಚ ನಿರ್ವರ್ತಯತಿ. ತೇಜಃ ಕಾಯಸ್ಯ ಅಶಿತಪೀತೆ ಪರಿಚಾಯಯತಿ. ವಾಯುಃ ಶ್ವಾಸಾದಿಕಂ ಚಲನಂಚ ಸಾಧಯತಿ. ಆಕಾಶಧಾತುಃ ಅವಕಾಶಂ ಕಾಯಸ್ಯ ಅಂತಃಸುಷಿರಭಾವಂ ಕರೋತಿ. ವಿಜ್ಞಾನಧಾತುಃ ನಾಮರೂಪಾದಿಕೆ ನಿರ್ವರ್ತಯತಿ. ಏವಂ ತತ್ರ ಪ್ರತ್ಯಯೋಪನಿಬಂಧಃ ನಿರೂಪಿತಃ. ಹೇತೂಪನಿಬಂಧಃ ನಾಮ ತತ್ರ ಅವಿದ್ಯಾ ಏವ ಭವತಿ ಮೂಲಂ ಕಾರಣಂ. ಅವಿದ್ಯಾ ಏವ ತತ್ರ ಮೂಲಂ ಕಾರಣಂ ಭವತಿ. ತಾದೃಶ ಅವಿದ್ಯಾತಃ ವಿಷಯ ಪ್ರತೀತ್ಯಾದ್ಯಾತ್ಮಕಃ ಸಂಸ್ಕಾರಃ. ಸಂಸ್ಕಾರಾತ್ ಗರ್ಭಸ್ಥಸ್ಯ ಅಹಮಿತಿ ಆಲಯ ವಿಜ್ಞಾನಂ ಭವತಿ. ತಸ್ಮಾತ್ ನಾಮ ನಾಮ್ನಾ ಚ ನಾಮಾಶ್ರಯಂ ಶರೀರಕಾರಣೀಭೂತಂ ಪೃಥಿವ್ಯಾದಿ ಚತುಷ್ಟಯಂ ಉಚ್ಯತೆ. ತಸ್ಮಾತ್ ಶರೀರಂ ಪ್ರಾಪ್ಯತೆ. ತತಃ ಇಂದ್ರಿಯಜಾತಂ. ತತಃ ವಿಷಯ ಸಂಬಂಧಃ ಭವತಿ. ತತಃ ಸುಖಾದಿಕಂ ಜಾಯತೆ. ತತಃ ವಿಷಯತೃಷ್ಣಾ ಭವತಿ. ತತಃ ಪ್ರವೃತ್ತಿಃ. ತತಃ ಧರ್ಮಾಧರ್ಮೌ. ತತಸ್ತು ಗರ್ಭವಾಸಃ. ಏವಂ ಗರ್ಭವಾಸಾದಾರಭ್ಯ ಗರ್ಭವಾಸಪರ್ಯಂತಂ ಏತತ್ಸರ್ವಂ ಪ್ರಚಲತಿ. ಏವಂ ಪ್ರತೀತ್ಯ ಪ್ರಾಪ್ಯ ಸಮುತ್ಪಾದಃ ಸಮುತ್ಪತ್ತಿಃ ಕಾರಣಸ್ವಭಾವಾದೇವ ನ ತತ್ರ ಚೇತನಃ ಕಾರಣಂ. ಕಾರಣಸ್ವಭಾವಾದೇವ ಭವತಿ ಇತಿ ಸಮುದಯಃ ತತ್ರ ದುಃಖಕಾರಣಂ ಇತಿ ನಿರೂಪಿತಂ ವರ್ತತೆ. ಅನಂತರಂ ಭವತಿ ಮಾರ್ಗಃ ತೃತೀಯಂ ಆರ್ಯಸತ್ಯಂ. ಸಮುದಯ ನಿರೋಧೋಪಾಯಃ ಏವ ಮಾರ್ಗಃ ಇತ್ಯುಚ್ಯತೆ. ನಾಮ ದುಃಖಕಾರಣಂ ಕಿಮಸ್ತಿ ತಸ್ಯ ಛೇದನಂ ಕರಣೀಯಂ. ದುಃಖಕಾರಣಂ ಸಮುದಯಃ ಅತಃ ತಸ್ಯ ನಿರೋಧಃ ಕರ್ತವ್ಯಃ ಸ ಏವ ಮಾರ್ಗಃ ಇತಿ ಉಚ್ಯತೆ. ಸ ಚ ಕಿಂ ಭವತಿ ತತ್ವಜ್ಞಾನಂ. ಯತೋಹಿ ಅವಿದ್ಯೆಯಾ ಖಲು ಸರ್ವಂ ಸಮಾಪನ್ನಂ. ಅತಃ ತಸ್ಯ ನಿಬರ್ಹಣಾಯ ಅವಿದ್ಯಾ ನಿವಾರಣಾಯ ಅಸ್ಮಾಭಿಃ ತತ್ವಜ್ಞಾನಂ ಸಂಪಾದನೀಯಂ ಭವತಿ. ತಚ್ಚ ಪ್ರಾಚೀನ ಭಾವನಾಬಲಾತ್ ಭವತಿ ಇತಿ ಪರಮಂ ರಹಸ್ಯಂ ಇತಿ ತೈಃ ಉಚ್ಯತೆ. ನಾಮ ಪ್ರಾಚೀನ ಭಾವನಾ ಸಂಸ್ಕಾರ ಪ್ರಾಚೀನ ಬಹುಜನ್ಮಸು ಸಂಪಾದಿತೇನ ಜ್ಞಾನೇನ ಅಂತಿಮೇ ಕಸ್ಮಿಂಶ್ಚಿತ್ ಜನ್ಮನಿ ಅಸ್ಮಾಕಂ ತಾದೃಶಂ ಜ್ಞಾನಂ ಉತ್ಪದ್ಯತೆ. ತೇನ ಜ್ಞಾನೇನ ಸಹ ಮುಕ್ತಃ ಭವತಿ ಇತಿ ಬೌದ್ಧ ದರ್ಶನಸ್ಯ ಅಭಿಪ್ರಾಯಃ. ಅನಂತರಂ ಭವತಿ ನಿರೋಧಃ ಚತುರ್ಥಂ ಆರ್ಯಸತ್ಯಂ. ಅಯಮೇವ ಅಪವರ್ಗಃ ಸರ್ವಕ್ಷಣಿಕತ್ವ ಸರ್ವನೈರಾತ್ಮ್ಯ ವಾಸನಾ ಏವ ನಿರೋಧಃ. ತತ್ರ ಸರ್ವಂ ಕ್ಷಣಿಕಂ ಕ್ಷಣಿಕಂ ಸರ್ವಂ ನಿರಾತ್ಮಕಂ ಇತ್ಯಾದಿ ಯದ್ ಜ್ಞಾನಂ ಉತ್ಪದ್ಯತೆ ತದೇವ ಮೋಕ್ಷಃ ಇತಿ ತೈಃ ಉಚ್ಯತೆ. ಏವಂ ಏತಾವತ್ಪರ್ಯಂತಂ ಅಸ್ಮಾಭಿಃ ಬೌದ್ಧಮತೆ ಪಂಚ ಇಂದ್ರಿಯಾಣಿ ತದ್ವಿಷಯಾಃ ಮನಶ್ಚ ಏಕಾದಶ ತತ್ವಾನಿ ಧರ್ಮಾಯತನಾನಿ ಇತಿ ಅಸ್ಮಾಭಿಃ ಅಧಿಗತಾನಿ. ತಥಾ ಜಾತಿ ಜರಾ ಮರಣ ಭವ ಉಪಾದಾನ ತೃಷ್ಣಾ ವೇದನಾ ಸ್ಪರ್ಶ ನಾಮ ರೂಪ ವಿಜ್ಞಾನ ಸಂಸ್ಕಾರ ಅವಿದ್ಯಾರೂಪಾಣಿ
ದ್ವಾದಶ ಆಯತನಾನಿ ಚ ತೈಃ ಸ್ವೀಯ ಸಿದ್ಧಾಂತೆ ಪ್ರತಿಪಾದ್ಯಂತೆ ಪ್ರತ್ಯಕ್ಷಂ ಅನುಮಾನಂ ಚ ಇತಿ ದ್ವೇ ಏವ ತನ್ಮತೆ ಪ್ರಮಾಣೇ ಭವತಃ ಇತ್ಯುಕ್ತ್ವಾ ಅಹಂ ವಿರಮಾಮಿ ಧನ್ಯವಾದಾः.